एते महानुभावाः मत्तूरुनगरस्थ आन्ध्रगीर्वाण विद्यापीठे अध्यापकरूपेण प्राचार्यरूपेण कार्यं कृत्वा विरमणं कृतवन्तः। विरमणानन्तरं सर्वत्र संस्कृत प्रचारं कुर्वन्तः सन्ति। एतैः महानुभावैः नैके ग्रन्थाः रचिताः सन्ति। एवं विभिन्नासु संस्थासु एवं विविध विद्यालयेषु एते महानुभावाः संस्कृत शास्त्र संबद्ध व्याख्यानानि बहूनि असंख्याकानि कृतवन्तः एते महाशयाः। एवं एतेषां महाशयानां व्याख्यानम् अद्य अस्माकं सम्पन्नमस्ति, सौभाग्यवशात् अस्माकं सम्प्राप्तमस्ति। एवं एतेभ्यः पुनरेकवारं स्वागतं व्याहरामि। ततः पूर्वम् अध्यक्षभाषणं कर्तुं नीलकण्ठमहोदयान् धन्यवादाः संतोष। हरिः ओम् श्री गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। महान् अयं प्रमोदः यथा अस्माकं संतोष जोशी महोदयेन उक्तं महर्षि सांदीपनी राष्ट्रीय वेद विद्या परिषत् उज्जयिनीस्थ संस्थायाः सौजन्येन वेदोऽखिलो धर्ममूलं सर्वेषां वेद विज्ञानम् इति वेद विज्ञान शतव्याख्यान सोमालिकायाम् अद्य नवमं कुसुमं वर्तते। अद्य अस्मान् उद्बोधयितुं नवमं व्याख्यानं प्रदातुम् अस्मद् अभ्यर्थनाम् अङ्गीकृत्य आन्लैन् माध्यमेन अत्र सम्प्राप्ताः वर्तन्ते मधुराभाषिणः पुरुषार्थतत्त्वज्ञाः असामान्यप्रतिभावन्तः परमभागवतोत्तमाः पुरुषान्तरकोविदाः निरंतर संस्कृत भारती समुपासकाः ऋषिकल्पाः आचार्य दोर्बल प्रभाकर शर्मा वर्याः अत्र विराजन्ते। भवन्तः सर्वे जानन्ति वेदोक्तः परमो धर्मः धर्मशास्त्रेषु चापरः शिष्टाचारश्च शिष्टानां त्रिविधं धर्मलक्षणम् इति। किमर्थमिति चेत् वेदोऽखिलो धर्ममूलम् इति आरम्भे अस्माभिः उक्तं। तादृश वेदप्रोक्त धर्मस्य वैशिष्ट्यं वक्तुं सरस्वती श्रुतिमहती महीयताम् इति शीर्षिकाम् आधारेण वेदोक्त धर्मस्य वैशिष्ट्यम् अस्मान् उद्बोधयितुम् अत्र सम्प्राप्ताः आचार्याः दोर्बल प्रभाकर शर्मा वर्याः। तानहं पुनः एकवारं संस्कृत अकादमी पक्षतः तेभ्यः स्वागतं व्याहरन्
तान् सविनयं सम्प्रार्थये अस्मान् उद्बोधयन्तु इति। आचार्याः स्वागतम्। आरम्भं कुर्वन्तु। अन्म्यूट् कुर्वन्तु। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। या सत्संस्कृतिसम्प्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते सा भाषाद्युसदां सदा विजयताम् आचन्द्रतारारुणम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। वन्दे भारतमातरम्। स्वधाम्ना काण्डेन प्रतिहततमस्काण्डमनिशम् सुधासद्र्यग्दृग्भ्याम् अनितविनयिच्छात्रनिकरम् मुधा कुर्वत् श्रेष्ठप्रतिभटवचो हेतुरहितम् निधायान्तर्वन्दे अयवदनरूपं हृदि गुरोः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। नारायणसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जं दुहाना धेनुर्वाक् अस्मान् उपसुष्टुता हेतु। यः परमात्मा अस्माकं सकलविध बुद्धिः प्रेरयति सर्वाणि इन्द्रियाणि प्रवर्तयति तस्य परमात्मनः श्रेष्ठं तेजः ध्यायन्तः वयं सर्वेपि सान्दीपनि वेदविज्ञान गुरुकुलस्य माध्यमेन तद्विश्वविद्यालय माध्यमेन वयं वेदविज्ञानस्य चिन्तनं कर्तुं वयं सर्वेपि अत्र उपस्थिताः। वेदविज्ञानं सर्वत्र व्याप्नुताम्। पूर्वं व्याप्नोत्, इदानीं व्याप्नुताम् इति पुनरपि वयम् आशास्महे। व्याप्नोत् व्याप्नुताम् इत्यनयोः अभिप्रायं भवन्तः जानन्त्येव। इदानीं प्रयत्नं वयं सम्यक् कुर्मः चेदेव अनन्तरम् अस्माकं लक्ष्यस्य सिद्धिं कदाचित् द्रष्टुं शक्नुमः अथवा कदाचित् अनुभोक्तुं शक्नुमः, कदाचित् ऊहितुमपि शक्नुमः भविष्यति एवं भविष्यति इति। अस्माकं भारतीयानां सर्वेषामपि वेदः परमप्रमाणम्। वेदं विना भारतीय जीवनं नास्ति, भारतीय सिद्धान्ताः न सन्ति।
इदानीं वेदस्य वास्तवं तत्त्वं न ज्ञायते तर्हि वयम् अज्ञाः इव अनुभूयमानाः स्मः। वयं कश्चित् वेदपण्डितः कृत्यर्थं सम्यक् बुद्ध्वा यदि तत् श्रुत्यर्थं सम्यक् प्रसारयति तदा महान् मोदः अनुभवश्च भवति सर्वेषाम्। प्रसाद आपने इधर इधर ना అక్కడ గట్టి మాట్లాడకూడదా అయితే నేను గుడి పెడతాను మరి నేను గట్టిగా కట్టొచ్చు కదా। अतः वेद विज्ञानस्य वृद्ध्यर्थं वयं प्रयतामहे। साधारणतया ये वेदं जानन्ति ते अर्थं न जानन्ति, ये अर्थं ज्ञातुं शक्नुवन्ति ते वेदं न पठन्ति इति एषः क्लेशः प्रथमम् आरब्धः अस्माकम्। शब्दरूपेण वेदस्य संरक्षणम् एकं बृहत् कार्यम्। मध्यमकाले यदा अस्माकं भारतदेशस्य आक्रमणानि बहूनि अभवन् तदानीम् आत्मरक्षायै प्रथमं जीवनं मुख्यं, तदनन्तरम् अस्माकं विज्ञानं मुख्यम् इति जानन्तः वेदपण्डिताः स्वयं भिन्नमार्गे प्रवृत्ताः पूर्वम्। तथापि संस्कारः तेषां दृढः, कथञ्चित् वेदमार्ग एव भवेत् इति। अतः तेषां सर्वेषामपि मानसिकं तपः कार्यमकरोत्, अस्मान् सर्वानपि मार्गे अचोदयत्। वयम् इदानीं वेदस्य अर्थचिन्तनं कर्तुं शक्नुमः इत्युक्ते मूलस्य वेदस्य रक्षणमस्ति इति कृत्वा एव वयम् इदानीं किञ्चित् अर्थचिन्तनं कर्तुं शक्नुमः। तथा यदि न रक्षितः भवति वेदः तर्हि वेदस्य अपि गौरवं न भवेत्। अनेके प्रयत्नाः जाताः वेदरक्षणार्थं। ग्रन्थरूपेण वेदानां रक्षणं बहवः कृतवन्तः, इदानीमपि कुर्वन्तः सन्ति। किन्तु वेदस्य रक्षणं बहुविधं भवति। शब्दरूपेण रक्षणम्, अर्थरूपेण रक्षणं, सम्प्रदायरूपेण रक्षणं, लक्ष्यरूपेण रक्षणम्, एवं अनुभवरूपेण रक्षणम्। तत्र सर्वतोमुखरक्षणं कर्तुं वयं दीक्षामपि एकां स्वीकुर्मः। सर्वत्रापि अयमेव मार्गः उत्तमः इति उच्यते। वेदस्य लक्ष्यं धर्मं वयं सर्वेपि चिन्तयामः। वेदोऽखिलो धर्ममूलम् इति अस्माकं प्रमाणं, श्रुतिश्च। धर्मस्य सर्वस्यापि सत्त्वे प्रमाणमपि वेदः एव।
अस्माकं गृह आचार्येष्वपि वेद एव प्रमाणम्। वयं न जानीमः कुत्र कस्मिन् स्थाने अयं मार्गः निर्दिष्टः अस्ति, वेदस्य अध्ययनं न कृतवन्तः इति कृत्वा वयं न जानीमः। कदाचित् अध्ययनं कृतवन्तः किन्तु अर्थं न चिन्तितवन्तः, अतः वयं न जानीमः। अतः उभयथा रक्षणेनैव शब्दरक्षणम् अर्थरक्षणं च यदि वयं न कुर्मः तदा वेदरक्षणं न भवति। वेदरक्षणं न भवति तर्हि वेदस्य प्रामाण्यमपि वयं विस्मरामः। एतस्मिन् मध्ये काले अयमेव अभवत्। ये अर्हाः अनर्हाः इति भेदं कल्पितवन्तः, अतः अथवा भेदः अस्ति, भेदः न कल्प्यते, अस्ति भेदः विश्वे। वेदं ग्रहीतुं शक्नुवन्ति न शक्नुवन्ति, एतत् कार्यं कर्तुं शक्नुवन्ति न शक्नुवन्ति, ज्ञानं प्राप्तुं शक्नुवन्ति न शक्नुवन्ति, मेधा यत् अस्य वर्तते नास्ति इति वयं निर्णयं कर्तुं शक्नुमः, स्वानुभवेन निर्णयं कर्तुं शक्नुमः। किन्तु सर्वतोमुखमपि रक्षणम् आवश्यकम्। तदर्थं संस्कृतज्ञत्वम् अत्यन्तम् आवश्यकम्। विना संस्कृतज्ञानं वेदस्य वा शास्त्राणां वा रक्षणं न भवति। अतः संस्कृतस्यापि रक्षणं, संस्कृतभाषणस्य रक्षणं, एवं परंपरा प्राप्त अर्थस्य रक्षणं कर्तव्यं। तदर्थमेव अंगानि उद्भूतानि। एवं उपांगान्यपि मीमांसा, न्यायशास्त्रं, धर्मशास्त्रं, पुराणम् अपि वेदस्यैव अंगानि भवन्ति, उपांगानि अपि भवन्ति। शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा कल्पश्चेति षडंगानि वेदस्याहुर्मनीषिणः। एवं आयुर्वेदः, धनुर्वेदः, स्थापत्यवेदः, एवं संगीतम् इति कृत्वा चतुर्विध उपवेदाः अपि तत्र सन्ति। एते सर्वेपि वेदशब्देन वा वेदांगशब्देन वा वेद उपांगशब्देन वा उच्यन्ते। एतेषां सर्वेषामपि प्रामाणिकता अस्माभिः प्रथमम् अनुभवितव्या। तस्य अनुभवस्य कृते प्रथमं विश्वासः अपेक्षितः। विश्वासः संपदां मूलम्। प्रथमं श्रद्धा आवश्यकी। वयं केचन श्रद्धां विना वेदरक्षणं कुर्मः, केचन श्रद्धयापि वेदरक्षणं कुर्मः। कथञ्चित् भवतु, वेदस्य तु रक्षणं करणीयमेव। अतः वेदार्थज्ञानं सर्वेषाम् अपेक्षितम्। एतदस्माकं पूर्व आचार्यैः शङ्करैरपि कर्मणि सर्वेषाम् अधिकारः न वर्तते, ज्ञाने तु सर्वेषाम् अधिकारः अस्ति। अतः वेदार्थज्ञानं भिन्न भिन्न मार्गेण वयं प्रसारयामः। प्रथमं भारतीयानां सर्वेषामपि संस्कृतज्ञानम् आवश्यकम्।
पूर्वकाले नाटकानि सर्वाणि प्रदर्श्यन्ते स्म संस्कृतभाषयैव। यतः अस्माकं सर्वेषां जनानां परस्पर संधानकरी भाषा संस्कृत भाषा एव। अतएव ते श्रोतारः यथा मातृभाषाम् अप्रयत्नेन वयं जानीमः। यतः माता वदति, पिता वदति, बन्धुर्वदति, संबंधी जनः वदति, असंबंधी जनः अपि वदति। एवम् अप्रयत्नेन मातृभाषायाः इदानीं वृद्धिः अभवत्। किन्तु तेनैव कारणेन सर्वमातृभाषायाः विस्मरणमपि जातम्। मातृभाषायाः अप्रयत्नेन अवगमनं भवति स्म। इदानीं वयं सर्वेपि भाषणं कुर्मः इति कृत्वा एव शिशुः अपि प्रयत्नं कृत्वा भाषणं करोति। एवं संस्कृतज्ञानमपि तथैव भवति स्म। उत्सवः अथवा यत्किञ्चित् कार्यविशेषः समाजे वर्तते, तत्र संस्कृतेनैव निर्देशः कर्तव्यः, संस्कृतेनैव व्याख्यानं करणीयम्। जनाः बहुभाषाभाषिणः भवन्ति, लघुराज्येपि बहुभाषाभाषिणः जनाः भवन्ति स्म अस्माकं देशे। इदानीं तत्तत् प्रान्तभाषा इति वयं वदामः, किन्तु पूर्वं प्रान्तभाषा इति नास्ति। भारतदेशः अथवा आर्यावर्तः, पुण्यभूमिः इत्येव नामानि देशस्य आसन्। भारतं राष्ट्रम्, एतादृशं कार्यम् अस्माभिः आचरितुं शक्तं, यत् सामान्य नाटकान्यपि संस्कृतेनैव प्रदर्शितानि स्म भवन्ति स्म। कालिदासः अपि जनानां सर्वेषाम् आगमनानन्तरं नट्या सह भाषणं कुर्वन् सः वदति स्म, अत्र जनाः सर्वेपि आगताः, एतेषाम् अवगमनार्थं किमपि अस्माभिः प्रयोक्तव्यं खलु, किं प्रयुञ्ज्महे। अतः अत्र उत्सवः वर्तते, जनाः सर्वेपि उपविष्टाः। कदाचित् शिवस्य महान् उत्सवः भवति, शिवरात्रि उत्सवः भवति, अथवा संक्रांति पर्व वर्तते। जनाः सर्वेपि आगच्छन्ति, उपविशन्ति मन्दिरे। विजयदशमी पर्व अथवा यत्किञ्चित् भिन्न भिन्न पर्वसु ग्रामजनाः सर्वेपि एकत्र सम्मिलिताः भवेयुः। गृहे एव पाकं कृत्वा भोजनं कृत्वा उत्सवं कुर्युः इति न। उत्सवाः सर्वेपि ग्रामोत्सवाः एव। इदानीं केवलम् एकः उत्सवः तत्र वर्तते। विजयदशमी पर्वणि तेलङ्गानायां सर्वेपि जनाः, पुरुषाः सर्वेपि मिलित्वा गत्वा एकत्र शमी पूजां वा कृत्वा अथवा पक्व सस्य
शाखां तस्य भूमितः छित्त्वा वा आनयनम् इति सामूहिककार्यक्रमः भवति। तत्र यदा जनाः उपविष्टाः भवन्ति तदानीं संस्कृतभाषया एव नाटकं प्रदर्शनीयम्। तदा भाषाणां समस्याः नासन्। वयम् इदानीमपि शृणुमः तमिलप्रान्ते महाराष्ट्रभाषायाः बहु व्याप्तिः वर्तते। कथं तमिलजनानां महाराष्ट्रसम्बन्धः इति वयं न जानीमः। शिवाजी राजा आसीत्, सः तत्रत्यान् अत्र अत्रत्यान् तत्र योजितवान्। एवं भिन्न भिन्न कार्यं पुरस्कृत्य जनाः आगच्छन्ति स्म। श्रीकृष्णदेवरायः कर्णाटकदेशे राज्यप्रतिष्ठां कृतवान्, विजयनगरसाम्राज्यप्रतिष्ठापनं कृतवान्। किन्तु तत्र तेलुगुजनाः, तेलुगुपण्डिताः अत्यधिकं सम्भाविताः। अतः तेलुगुभाषा वृद्धिः अपि अभवत्। तत्र कारणं किमित्युक्ते सर्वेपि संस्कृतं जानन्ति, एतदेकमेव कारणं। सर्वेपि ग्रन्थान् रचितवन्तः, स्वस्वभाषासु रचितवन्तः कदाचित्, किन्तु संस्कृतस्य प्राबल्येनैव एवं जातम्। अतः वेदस्य रक्षणार्थं, वेदार्थस्य रक्षणार्थं संस्कृतभाषायाः रक्षणम् एकम् अत्यन्तम् आवश्यकं भवति। अत एव तद्वारा वेदस्य वेदार्थस्यापि ज्ञानं सुखं भवति। अत एव अप्रयत्नेनैव जनाः संस्कृतस्य श्रवणं कुर्युः। इदानीं तादृशः प्रयत्नः क्रियते अनेन सान्दीपनि विश्वविद्यालयेन। वयं श्रावयामः प्रथमं, ते न जानन्ति इति अतः वयं यस्मिन् कस्मिन्नपि स्थाने भवामः संस्कृतं श्रोतव्यमेव। एतद् भारतदेशस्य भारतत्वं भवति। इदानीमपि वयं पश्यामः, सर्वत्र एका संस्कृतिः वर्तते, तत् केवलं संस्कृत आश्रिता संस्कृतिः। संस्कृतभाषा यदि नास्ति तर्हि भारतदेशस्य भारतत्वमपि न भवति। अतिथिमर्यादारूपेण वा अथवा उत्सवयज्ञादिरूपेण वा इदानीमपि वयं संस्कृतभाषामेव आश्रयामः। अतः वेदरक्षणार्थं ये प्रवृत्ताः भवन्ति ते संस्कृतरक्षणार्थमपि प्रवृत्ताः भवेयुः। वेदपाठशालासु सर्वत्रापि संस्कृतं नाद्रियते कुत्रचित्, किन्तु वेदपण्डिताः एव यदि प्रयत्नं कृत्वा वेदार्थचिन्तनम् अस्माकं मुख्यम्, अतः वयं वेदार्थस्य व्यापनं कुर्मः, वेदार्थस्य अनिवार्यतां कुर्मः, अस्माकमपि वेदार्थस्य ज्ञानम् आवश्यकम्, एवं समाजजनानामपि वेदार्थस्य ज्ञानम् आवश्यकमिति अध्ययनकाले एव वेदार्थविषये श्रद्धा भवेत्। द्विविधा वेदार्थविषये श्रद्धा। वेदार्थः सामान्यार्थः भवति, वेदार्थः विशिष्टः अपि भवति। विशिष्टः अर्थः यागः इति मीमांसकाराः उक्तवन्तः। मीमांसाशास्त्रं वदति
वेदस्य मुख्यः अर्थः कः इत्युक्ते यज्ञः एव। यज्ञार्थमेव वेदस्य रक्षणम् आवश्यकम्। यज्ञार्थमेव अङ्गानां ज्ञानम् अपेक्षितम्। यज्ञार्थमेव सर्वेपि वेदाः अध्येतव्याः। कः वेदभागः कुत्र उपदिश्यते, कुत्र प्रयुक्तः भवति, तत्र तत्र तत्तत् वेद अर्थविषयाः तत्र तत्र रक्षणीयाः। तदर्थं सहजतया एव संस्कृतज्ञानं भवेत्। अतः वास्तवार्थं ज्ञातुं चर्चा आवश्यकी। इदानीं वयमपि सर्वेपि तत्तत् मातृभाषाभाषिणः। मातृभाषाभाषणेनापि पूर्णम् अवगमनं न भवति। सामान्यतः व्यवहारं कर्तुं सर्वेपि शक्नुवन्ति, किन्तु एकस्य पोतनपद्यस्य वा अर्थं स्पष्टतया ज्ञातुं न शक्नुवन्ति। तत्र कारणं किमित्युक्ते संस्कृतज्ञानाभावः अपि एकं कारणम्। द्वितीयः अंशः वर्तते, वयं साहित्यं शब्दं वयं न चिन्तयामः। शब्दस्य मुख्यः अर्थः कः इत्युक्ते अस्माकं मुख्यः। अतः वेदार्थस्य अपि अर्थस्यापि एकः मुख्यः अर्थः वर्तते हितम्। सर्वजनहितमेव अर्थं वयं चिन्तयामः। तत्रैव कालिदासः वदति, अहं शाकुन्तलं नाटकं सर्वमपि श्रावितवान् अथवा प्रदर्शितवान्। दुष्यन्तः अपि राजा भरतं प्राप्य भरतवाक्यं चिन्तयति। किम् आवश्यकमिति पार्वती परमेश्वरौ यदा प्रसन्नौ तदानीं प्रार्थयति। अथवा यदा महर्षिः काश्यप मारीच महर्षिः यदा भवति तस्य समीपे अपि प्रार्थनं करोति। प्रवर्ततां प्रकृतिहिताय पार्थिवः सरस्वती श्रुतिमहती महीयताम्। अत्र पाठभेदाः बहवः सन्ति। सरस्वती श्रुतिमहसां महीयसाम् इति एकः पाठः अस्ति। सरस्वती श्रुति अतः प्रवर्ततां प्रकृतिहिताय पार्थिवः। सरस्वती श्रुतिमहसां महीयसां। सरस्वती अपि प्रकृतिहिताय प्रवर्तताम् इत्यपि श्रुतिमहसां सरस्वती महीयताम् इति। महीयसां श्रुतिमहती सरस्वती प्रवर्तताम् इति बहुविधतया वयं व्याख्यानं कर्तुं शक्नुमः। पाठभेदाः अपि सन्ति तत्र। किन्तु अहम् एकं पाठं स्वीकृतवान्। सरस्वती श्रुतिमहती महीयताम्। श्रुतिमहती सरस्वती। श्रुति द्वारा एव सरस्वती महती भवति। अथवा श्रुतिमहसां सरस्वती इत्यपि मम प्रियमेव पाठम् इति अहं भावयामि। अतः श्रुतिमहसां जनानां या सरस्वती वाक् वर्तते सा सर्वत्र महीयताम् व्याप्नुयात्। व्याप्नुतां सरस्वती।
सरस्वती शब्दस्यैव अर्थः वर्तते। देवता इति वाक् इत्यपि। अमरकोशे वाचः पर्याय शब्दाः, सरस्वती देवी पर्याय शब्दाश्च न भिन्नाः उक्ताः। ब्राह्मी तु भारती भाषा, गीर्वाक् वाणी सरस्वती इति। इतोपि वाचः पर्याय शब्दाः सन्ति, किन्तु सरस्वती पर्यन्तम् एते वाक् बोधकाः एवं देवता सरस्वती बोधकाश्च। एषा सरस्वती श्रुतिमहती। वेदः नास्ति चेत् सरस्वत्याः वाचः केवलं व्यवहारमात्रार्थता स्यात्। यदि वेदाः न सन्ति, अस्माकं देशस्य गौरवमपि न स्यात्। यदि वेदाः न सन्ति, इदानीं पुराणानि, इतिहासाः एतेपि न स्युः। यथा इतर देशेषु केवलं सामान्य जीवनमेव प्रबोध्यते, यत्किंचित् करोतु जीवतु। किन्तु अस्माकं भारतीयानां तु पिता यथा जीवितवान् तथा भवान् जीवतु, अयमेव धर्मः। वेदे विद्यमानः धर्मः कः इत्युक्ते मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव इत्येते प्रथमं चत्वारः उपदेशाः एव भारतीय धर्मे मुख्य अंशभूताः। इदानीं स्ववृत्ति विषये एव अस्माकं निश्चितत्वं नास्ति। ज्ञाने ज्ञानस्य कृते प्रयत्नं कर्तुं वयं श्रद्धारहिताः जाताः। बलात्कारेण संस्कृतात् यदा भ्रष्टाः, संस्कारेभ्यः भ्रष्टाः, एवं धर्मात् यदा भ्रष्टाः, तदा जीवनं कथं भवति इति इदानीं स्वयं वयं पश्यामः। अस्माकं दृष्टेः पुरतः एव इदानीं मम तु अनुभवः वर्तते। मम बाल्ये यादृशी स्थितिरस्ति, तादृशी स्थितिः जनानाम् आवश्यकी वर्तते इति इदानीं सर्वेपि चिन्तयन्तः सन्ति। इत्युक्ते गृहे स्वस्वधर्म प्रबोधकाः केचन भवेयुः। स्वस्व जीवन प्राधान्यं ये वदन्ति ते भवेयुः। इदानीं एषा वृत्तिः अल्पा वृत्तिः, एषा वृत्तिः उत्कृष्टा वृत्तिः इति या पद्धतिः आगता, सापि पद्धतिः केवलं श्रुतिमहती पद्धतिरेव। वेदाध्ययनं क्रियते स्म, वेदरक्षणार्थं भाषारक्षणं, भाषारक्षणार्थं वेदरक्षणं, शास्त्ररक्षणम् इति ग्रामे जनाः सर्वेपि प्रतीक्षां कुर्वन्ति स्म ग्रामवृद्धस्य कृते। ग्रामवृद्धः कः भवति स्म इत्युक्ते यः वेदाभिज्ञः, यः शास्त्राभिज्ञः, यः ज्योतिषिकः, यः वैयाकरणः, यः पुराणं वदति, वक्ता पुराणवक्ता, यः इतिहासं वदति, स एव ग्रामे सर्वैरपि पूज्यते स्म। किमर्थं सर्वैरपि पूज्यते स्म इत्युक्ते श्रुतिमहती सरस्वती तेन रक्षिता। तेन अन्यस्य कृते बोधः न कर्तव्यः इति
क्रूर भावनया वेदस्य रक्षणं न कृतम्। वेदः स्वरहीनः न भवेत्। वेदः अपभ्रंशार्थ प्रधानः न भवेत्। वेदः यस्य कस्यचित् धनिकस्य अभिमत अर्थ बोधनार्थं न भवेत्। वेदः एकस्य वाक्शूरस्य वचनेन तद् वाक्शूर वचन अधीना न भवेत्, अधीनः न भवेत्। वेदः परंपरागतस्य अर्थस्य रक्षणं कर्तव्यम् अस्माभिः। यदि परंपरागतः अर्थः नास्ति, अद्य एकः अर्थः अस्माभिरुपदिष्टः, श्वः एकः अर्थः उपदिश्यते, तर्हि वेदानां गौरवं न स्यात्। आसेतु शीताचलम् आप्राक् पश्चिम समुद्रं, सर्वत्रापि वेदस्य एक एव अर्थः, वेदस्य एक एव स्वरः, वेदस्य एका एव भूमिका, वेदस्य एकमेव साधनं, तत् वेदार्थं मम जीवनमिति भावनम्। मम जीवनं वेदार्थमिति ये चिन्तयन्ति ते इदानीमपि गौरवं प्राप्नुवन्ति समाजे। वेद अतः इदानीं गृहेषु अपि तथा वेदरक्षणकर्तारः जनाः न सन्ति, नष्टाः। कानिचित् कुटुम्बानि, अंगुलीगणनीयानि कुटुम्बानि इत्युक्ते 12 वा 15 वा 20 वा वेदे प्रामाण्य बुद्धिमन्तः सन्ति। इदानीं यदा प्रामाण्य बुद्धिः वर्तते, यथाध्येतव्यं तथैव कर्मनिष्ठापि भवति। यदि वेदवचने प्रामाण्यं नास्ति तदा किमर्थं वेदस्य महत्त्वं भवति? अहं वेदस्य एकम् अर्थं वदामि, अन्यः वेदस्य एकम् अर्थं वदति। इदानीं भारतीय संस्कृतौ ये महाग्रन्थाः, इतिहासाः, काव्यानि, नाटकानि अपि आगतानि, यावत्पर्यन्तं संस्कृत वाङ्मयेनैव व्याख्यानानि आगतानि लोके, तावत्पर्यन्तं वेद विरोध विषयाः कुत्रापि न जाताः। सामान्य जनाः न जानन्ति इति कृत्वा वयं सम्यक् वेदं न अधीत्य जनप्रियार्थम् अथवा प्रियजनार्थं, जनप्रियार्थं वा प्रियजनार्थं वा यदा वयं तत् अनुमोदार्थं वयं मुखप्रीत्यर्थं अर्थरचना व्यवस्थां प्राप्तवन्तः, तदानीं सर्वत्र అయ్యా ఆగిపోయింది మహానుభావాः గురుచరణాः సంతోష్ చరవాణ్య సూచయతు సంతోష్ చరవాణ్య సూచయతు कश्चन लघु विघ्नः आगतः, क्षम्यताम्। वेदस्य यथाक्रमम् अर्थः इत्युक्ते
शास्त्रीय एव अर्थः वक्तव्यः इति यावत् यदा भावना आसीत् तदा वैदिकचर्चाः एव सर्वत्र व्याप्ताः आसन्। सर्वत्रापि चर्चाः, लघुग्रामेपि चर्चा भवति स्म। इदानीं वयं संस्कृतपरिषदः द्वारा वयं वेदार्थचिन्तनं कर्तुम् आरभामहे। प्रथमम् अस्माकम् अभिलषितार्थसिद्ध्यर्थं वेदः वा अथवा ऋष्यभिमत अर्थसिद्ध्यर्थं वेदः वा इति एवं चिन्तनं करणीयम्। इदानीं ममाभिलषितार्थसिद्ध्यर्थम् अहं वेदं व्याख्यामि, तदा ममाभिलाषः सिद्ध्यति, मम प्रियस्यापि अभिलाषः भवति। किन्तु समानधर्मः कथं जातः भारते, समाना व्यवस्था कथं जाता भारते, अभारते च असमाना व्यवस्था कथं जाता, अभारते च वैदिक अभाव कारणात् जीवनार्थमेव अध्ययनं वा जीवनमेव मुख्यमिति बुद्धिः कथं जाता। तत्र कारणं केवलं वर्तते अत्र प्रामाणिकार्थस्वीकरणार्थमेव सर्वेपि प्रयत्नं कृतवन्तः सर्वत्रापि। अत एव वेदार्थज्ञानार्थम् अंगानि अध्येतव्यानि। तावन्ति अंगानि पठितुं तावद् उपांगानि पठितुम् अस्माकं समयः अस्ति वा इति भ्रमः अपि तेषां नासीत्। अस्ति अस्माकं समयः, अध्ययनं कर्तव्यमेव इति कृत्वा काचन जातिः अपि केवलम् अध्ययनार्थे अंकिता अभवत्। अतः लघुग्रामेऽपि वा तस्य वचनं प्रमाणं भवति स्म, महति नगरेऽपि वा तस्य वचनं प्रमाणं भवति स्म। एवं तस्य व्याख्यानमेव स्वबुद्ध्या व्याख्यानं न करोति स्म कोऽपि जनः। तथा स्वबुद्ध्या व्याख्यानं न कर्तव्यमिति या भावना आगता सा सर्वत्र श्रुतिः अस्ति इति कारणतः एव सा भावना आगता। अत एव सरस्वती श्रुतिमहती महीयताम्, श्रुत्या एव महती भवति सरस्वती। तस्य व्याप्तिः आवश्यकी। इदानीमपि महान्तः जनाः प्रयत्नं कृत्वा स्वस्व भाषया स्वस्व बुद्ध्या स्वस्व संप्रदायार्थं व्याख्यानानि बहवः कृतवन्तः। विशिष्ट संप्रदायानां प्रवर्तनार्थं सर्वेपि प्रवृत्ताः जनाः, तथापि वेदं प्रमाणं स्वीकृतवन्तः। इति कृत्वा भारतदेशे मतभेदः नास्ति। मतभेदः व्यवहारार्थमेव मतभेदः आसीत्, किन्तु मूलविरोधी मतभेदः नासीत्। इदानीं मतभेदः आगतः, वेदप्रमाणवादी एव वेदप्रमाणवादिनं विरुणद्धि। एतादृशाः भावाः न भवेयुः। किमर्थं मतैक्यं भवेत् इत्यपि वेदः अस्माकं शासनमकरोत्। अतः कुत्रापि अध्ययने अश्रद्धा न भवति स्म। अन्यमते कदाचित् अश्रद्धा भवतु, किन्तु वेदे अश्रद्धा न जाता। अतः वेदवेदिनां अनुसरणेपि कोऽपि क्लेशः न जातः। अत एव कालिदासः उक्तवान्, प्रवर्ततां प्रकृतिहिताय पार्थिवः, पार्थिवः प्रकृतिहिताय प्रवर्तताम्। सरस्वती श्रुतिमहसां महीयसां प्रकृतिहिताय प्रवर्तताम् इत्यपि व्याख्यानं कृतवन्तः। सरस्वती अपि
प्रकृतिहितायैव वेदानां सर्वजनानां हितायैव वेदमहती सरस्वती वेदेन महसां महीयसां जनानां या वाक् वर्तते सा वाक् अपि प्रकृतिहिताय प्रवर्तताम्। महतां जनानां श्रुत्या ये महान्तः जाताः वेदाध्ययनं कृत्वा महान्तः तेषां वाक् तेषां मौनं न भवेत्। ते वाचा वास्तव सत्यार्थं बोधयेयुः। कस्यचित् संप्रदायस्य विरोधं न वदेयुः। कस्यचित् आचारस्य विरोधं न वदेयुः। सर्वेपि भिन्न भिन्न व्यवहारजनाः सन्ति, भिन्न भिन्न जीवन प्रवृत्तयः सन्ति जनाः। सर्वेषां हितं भवतु, एतदेव अस्माकं मुख्यं लक्ष्यं। राजा अपि प्रकृतिहिताय भवतु, सरस्वती अपि प्रकृतिहिताय भवतु। इत्युक्ते ज्ञानं यदधीनं सः ब्राह्मणः स्वजीवनं परंपरागत जीवनार्थं प्रयत्नं कुर्यात्। एवं तदानीं क्षत्रियः अपि परंपरागत जीवनस्य रक्षणमेव कुर्यात्। सः ग्रामे 100 वा 1000 वा वृत्तयः भवन्ति स्म। तदानीं सर्वोऽपि जनः स्ववृत्तिमेव स्वीकृत्य जीवनं कुर्यात्, परवृत्तिं न स्वीकुर्यात् इत्यपि तत्र दृढता आसीत् जनानां सर्वेषामपि। अतः सर्वेषु ग्रामेषु सर्वजनानामपि बन्धवः आसन्। तत्र भाषाविषय भेदः जनानां नासीत्। प्रमाणम् आवश्यकं तर्हि वेदः, शास्त्रं, वेदार्थः, संप्रदायज्ञः पुरुषः इत्येवमेव सर्वत्र भवति स्म। अतः एका नीतिः जायते स्म। वयं सर्वानपि किमपि वदामः, किन्तु वेदमातरं सरस्वतीं न किञ्चित् वदामः। वेदमातुः विषये अश्रद्धा न भवेत्। इदानीं पाश्चात्य व्यासना व्यामोहिताः जनाः, पाश्चात्य भाषाप्रियाः, पाश्चात्य भावप्रियाः, मुखप्रीत्यर्थं भाषणं कर्तुं श्रद्धावन्तः अपि जनाः यत् यः उत्तमः वास्तवः मुख्यः सत्यभूतः अर्थः तम अर्थं भिन्नं कृत्वा वदन्तः सन्ति। अन्येषु आचारविषयेषु स्वस्वमतस्यैव प्राधान्यं कुर्वन्ति। कथमेवं जातम् इत्युक्ते पाश्चात्यवासनया। जीवनं वेदार्थे न समर्पितमिति कारणतः अस्माकं दौर्भाग्यात् ममापि श्रुतिमहः न व्याप्तं। वेदस्य अध्ययनं न कर्तुं पारितं मया बाल्ये। मम के निषिद्धवन्तः, के निषेधं कृतवन्तः, भवान् वेदस्य अध्ययनं न करोतु इति अहं न जानामि। किन्तु अहं वेदार्थस्य वास्तवस्य वेदार्थस्य विवरणं कर्तुम् अहम् अनर्हः जातः। तत्र कारणं किमित्युक्ते श्रुतिमहती सरस्वती मया न सम्यक् अधीता। किन्तु किंचित् किंचित् बुधजन सकाशात् यदा अवगतं मया सत्यं, मया बाल्ये किमर्थं न अधीतं न जानामि।
गतानुगतिको लोकः इति कारणतया केवलं तदानीम् अध्ययनमित्युक्ते संस्कृतम् इति आसीत्। अध्ययनमित्युक्ते वेदः एव संस्कृतमेव इति उभयं यत्र आसीत् तादृशं वातावरणं मम नासीत्। किंचित संस्कृते प्रीतिरासीत्, वेदेषु अप्रीतिः आसीत्। तादृशकाले मम आविर्भावः जातः। अहम् इदानीं पश्यामि मदपेक्षया अत्यन्तं व्याकुले काले वयं स्मः, यत्र वयं वेदमपि न शृणुमः, शास्त्रमपि न शृणुमः, केवलं भौतिकव्यवहारमेव वयम् इच्छामः। अध्ययनमित्युक्ते आङ्ग्लाध्ययनमेव अध्ययनमिति काले वयं स्मः। यदि यत्किञ्चित् वक्तव्यं तर्हि आङ्ग्लभाषया उच्यते तर्ह्येव मम वचनं प्रमाणितं भवति इति काले स्मः वयम्। अतः संस्कृतज्ञाः अपि आङ्ग्लव्याख्यानमेव कुर्वन्तः सन्ति महत्वार्थम्। एवम् आङ्ग्लभाषायाः महत्त्वं कथमपि कल्पितं, कथं कल्पितमिति वयं न जानीमः। अरे रे, पञ्चवाक्यानि आङ्ग्लभाषायां व्यवहारः अस्ति, वयं प्रभुत्व उद्योगिनः, अस्माकं आङ्ग्लमेव अधीतम् अभवत्, अतः वयं संस्कृतं न जानीमः, वयं मातृभाषामपि न जानीमः, मातृभाषायां वक्तुमपि न शक्नुमः। एतादृशे काले वयं जीवामः इत्युक्ते एतत् दौर्भाग्यजीवनमेव इति अहं चिन्तयामि। अतः श्रुतिमहती सरस्वती महीयतामिति अस्माभिः इदानीं सान्दीपनि गुरुकुलस्य उद्देशः एषः अवश्यमेव सर्वत्र व्याप्तः भवेत्। अध्ययनम् इत्युक्ते भारतदेशे अध्ययनम् इत्युक्ते संस्कृतस्यैव अध्ययनमिति अत एव अहं प्रारम्भं कृतवान्। यदि एतादृशं प्रारम्भं न करोमि इतोपि जीवनस्य भिन्ना गतिः एवं मम व्यवहारस्य भिन्ना गतिः भवेत्। अतः दैवात् एतस्मिन् काले वा मम जन्म जातमिति मम पूर्वपुण्यं भावयामि। अतः तादृश काले इदानीम् अस्माभिः कुतश्चिदपि नापनेतुं शक्यते आङ्ग्लम्। यदि आङ्ग्लम् अपनीयते जीवनं न भवति जीवन इति प्रचारं वयमेव कुर्मः। अतः एवं दुष्प्रचारं कुर्वन्तः वयं श्रुतिमहती श्रुतिमहसां सरस्वती महीयतामिति वदन्तः कथं रक्षितुं शक्नुमः? अतः मम अभिप्रायः वर्तते, वेदस्य तात्पर्यं, वेदस्य अध्ययनं कर्तुं पुनः अस्माभिरेव जातिः सर्जनीया। अस्माभिरेव धैर्येण, मम बाल्यं नष्टम्, इदानीम् अहं बालः अस्मि, तर्हि इदानीमपि पुनः अध्ययनमेव कर्तुम् अहम् इच्छामि। वेदाध्ययनं कुर्यां, सरल संस्कृत भाषया वेदार्थस्य सर्वजनाः यथा जानन्ति तथा अहं प्रयत्नं कुर्याम् इति मम एकः संकल्पः इदानीमपि वर्तते। मम कालः वर्धतां, मम जीवन समयः वर्धताम्। अहं पुनरपि अध्ययनं कृत्वा पुनरपि शतवर्षपर्यन्तं वेदार्थस्य व्यापनं कर्तुं प्रयत्नं करोमि। अतः कालिदासस्य उद्देशः यः वर्तते तम् अहं प्रतिपादयितुम् इच्छामि। अयं मम उद्देशः न, कालिदासस्यैव उद्देशः अयम्। श्रुतिमहतां सरस्वती महीयताम्, श्रुतिमहसां सरस्वती महीयताम्। पाठः कथमपि भवतु, श्रुतिमहतां महीयसां, श्रुतिमहसां महीयसां वा
सरस्वती महीयतां सर्वत्र श्रुतेः एव प्राधान्यम्। जीवनस्य मूलभूताः ये अंशाः सन्ति ते सर्वेपि श्रमं न कृत्वा जीवनं कुरु इति वेदः वदति। माता पितृ मातृ वेदमनुच्य आचार्यः अन्तेवासिनमनुशास्ति। सः किमनुशास्ति? मातृदेवो भव इत्युक्ते हे पुत्री हे वत्से भवती किमधीतवती कथमधीतवती सर्वम् अधीतवती वा इति भवती न चिन्तयतु। माता यथा करोति तथा करोतु। हे वत्स भवान् अध्ययनं कृतवान् अध्ययनं समाप्तम् इति चिन्तयति खलु? पिता यथा प्रवर्तते तथा प्रवर्ततां भवान्। अतः प्रवर्तनम् आवश्यकं। कथं वा प्रवर्तनं? श्रुति महती सरस्वती यथा वदति तथा अस्माकं प्रवर्तनं भवेत्। सा किं वदति? मातृदेवो भव। मातृदेवो भव कुतः? माता जीवनं ददाति, पिता जीवनं ददाति, आचार्यः जीवनं ददाति। अतः ये केचित् वृत्तिरहिताः भवन्ति स्म पूर्वकाले ते सर्वेपि वेदाभिज्ञं वृद्धं जनं ग्रामे विद्यमानम् एकं तं जनम् आश्रयति स्म यः वेदं ज्ञातवान्। सः सर्वमपि कर्तुं शक्नोति इति विश्वासः अस्ति। इदानीमपि अहं दृष्टवान्, इदानीमपि केचन वेदमात्रार्थं जीवनं कुर्वन्ति, कर्मार्थं जीवनं कुर्वन्ति, यज्ञार्थमेव जीवनं कुर्वन्ति। तादृशाः अङ्गुलिगण्याः जनाः इदानीमपि सन्ति इत्युक्ते तस्य कारणं भारतदेशमूलभावः इतोपि न धूमायितः। इत्युक्ते जीवति इतोपि ज्वाला किञ्चित् वर्तते अस्माकं सर्वेषामपि हृदये वर्तते, किन्तु बहिर्वक्तुं संकोचं कुर्मः। धर्मस्य प्राधान्यं वक्तुं वयं संकोचं कुर्मः। वृत्तीनां प्राधान्यं वक्तुं वयं संकोचं कुर्मः। यदा यदा या वृत्तिः स्वीक्रियते सा वृत्तिः भवति। तया वृत्त्या वर्णभेदः अपि भवितुमर्हति, जातिभेदः अपि भवितुमर्हति इति वादे वयं पतिताः गलिताः। किन्तु वेदे किमुक्तं कुत्र उक्तम् इत्युक्ते स्मृतिषु यदुक्तं सदैव वेदेषु उक्तं भवति। श्रुतिषु किमुक्तं स्मृतिषु अपि तदेव उक्तं। किमर्थं स्मृति नाम इत्युक्ते वेदं मूलं विस्मृतवन्तः। वेदार्थं रक्षितुं पूर्वं श्रुतं मूलपदं न स्फुरति किं करोमि? चिंता नास्ति। ज्येष्ठाः उक्तवन्तः भवान् शिरोमर्दनं कृत्वा वा नखैः शिरः एवमेवं कृत्वा वा भवान् बाधां न करोतु। भवान् यावत् स्मरति तावदेकं ग्रन्थं लिख इति उक्तवन्तः। तदानीं स्मृत्वा अर्थान् लिखितवन्तः। तेव पुराणानि अभवन्, इतिहासाः अभवन्, तेव धर्मशास्त्राणि अभवन्। तत्रैव मीमांसाशास्त्रमपि आविर्भूतम्। एवं वेदस्य रक्षणार्थम् उपविद्याः इति इदानीम् उच्यन्ते ते सर्वेपि आसन्। अतः अध्ययनम् इत्युक्ते वेदाध्ययनं, शास्त्राध्ययनं, इतिहासाध्ययनं, एतत् सर्वमपि श्रुतिमहती आसीत्। इत्युक्ते परम्परया रक्षिता, ग्रन्थरूपेण न रक्षिता। ग्रन्थकरणम् अस्माकम् अभ्यस्तं नासीत्। इदानीमपि वेदस्य रक्षणं ये कुर्वन्ति ग्रन्थकरणं न कुर्वन्ति। ग्रन्थेन रक्षणं भवति इति वयं चिन्तयामः। ओ महोदय,
भवान् उपन्यासं वदतु। प्रसिद्धाः उपन्यासकाः सन्ति, तेषां वचनं कृत्वा वीडियो कुर्वन्तः उपविशन्ति जनाः, दृश्यं कुर्वन्तः तिष्ठन्ति। सर्वा दृष्टिः दृश्ये एव, न तु तदर्थे। श्रवणेन श्रवणं कर्तव्यं वा छायाग्रहणेन श्रवणं कर्तव्यं वा न जानन्ति जनाः। अतः एतमर्थं वदति श्रुतिमहसां महीयताम्। श्रवणेन यद् अध्ययनं भवति तदेव अध्ययनं। साक्षात् यद् गुरुमुखतः अध्ययनं भवति तदध्ययनम्। आधुनिककाले याः कलाः आगताः, यानि उपकरणानि आगतानि, तानि अपि एतदर्थे एव विनियोक्तव्यानि। इत्युक्ते इदानीं छायाग्रहणशक्तिः महती वर्तते, चलवाणी शक्तिः महती वर्तते। वयं सर्वाणि दृश्यानि स्वीकुर्मः, अस्तु स्वीकुर्मः, किन्तु किमर्थं स्वीकुर्मः? श्रावयितुं स्वीकुर्मः, पुनः पुनः मन्तुं स्वीकुर्मः, पुनः पुनः धारयितुं। बुद्धेः उपयोगमेव न कृत्वा केवलं पुस्तके अस्ति इति प्रदर्शनार्थं पुस्तकं न। अतः अभिज्ञानशाकुन्तलं मम सकाशे अस्ति इति अहं पुस्तकं दर्शयितुम् अहं न एकं श्लोकमपि अहं न कण्ठस्थं करोमि, एकश्लोकज्ञानमपि मम नास्ति। किमर्थं पुस्तकम्? अतः सर्वग्रन्थाः इदानीं प्रदर्शनार्थं, विवाहः प्रदर्शनार्थम्, एवं संस्काराः सर्वेपि प्रदर्शनार्थम् इति वयं चिन्तयामः। अस्तु प्रदर्शनार्थं भावयन्तु, किन्तु यदा मङ्गलसूत्रं धारयति सर्वे पश्यन्ति वा न वा इति पार्श्वे न पश्यतु। कन्यादर्शनं कुर्वन् छायाग्रहार्थं मङ्गलसूत्रं न धारयतु। एवं परस्पर वीक्षणार्थं सुमुहूर्ते वीक्षणं करोतु। प्रथमं छायाग्राहकं न पश्यतु। छायाग्राहकं तिष्ठ। इदानीं न संस्कृतज्ञानम् आवश्यकम् इदानीम्। अतः श्रुति महती महीयसा। केवलं व्यामोहार्थं सर्वं दृश्यकाव्यायामः। कः लाभः? अध्ययनार्थं, श्रवणेन गुरुमुखतः अध्ययनं क्रियम्। गुरुमुखतः अध्ययनं ये कारयन्ति तेषां संख्या वर्धनीया। अरे सर्वे संस्कृतम् अधीयते, तर्हि कः धनं ददाति इति चिन्तां प्रथमं त्यजतु। पूर्वे जनाः धनार्थं न पठितवन्तः। अतः सरस्वती श्रुतिमहती महीयताम्। सरस्वती श्रुतिमहसां महीयसां प्रवर्ततां प्रकृतिहिताय इति वा यथा पाठः अस्ति तथा वयं पठामः। अस्माकं गुरुः यथा उपदिशति तथा वयं पठामः। सरस्वती श्रुतिमहती महीयसाम् इत्यस्ति, महीयताम् इत्यस्ति, तर्हि तथैव सरस्वती श्रुति महसां महीयसाम् इति चेत् तथा, महीयताम् इति पाठः चेत् तथा, यथा अस्ति तथा गुरोः मुखात् श्रोतव्या भारती। अतः सा सरस्वती इत्युक्ते संस्कृत सरस्वती एव। सा सरस्वती इत्युक्ते वेद अंग उपांग सहित सरस्वती एव भवेत्। गुरुमुखात् वयं शृणुमः। तदानीं आचार्यस्य आराधनं कुर्वन्तः, जीवनार्थं पितरम् आराधयन्तः, संस्कारार्थम् एककुटुम्बत्वस्य सिद्ध्यर्थं मातरम् आराधयन्तः। यदि माता नास्ति कुटुम्बं नास्ति, जीवनं नास्ति। पिता नास्ति जीवनवृत्तिर्नास्ति। अतः
एवमेव आचार्यः नास्ति, संशयच्छेत्ता नास्ति, वास्तवविषयस्य विस्मृतस्य विषयस्य पुनः प्रतिपादकः न भवति, आचार्यः नास्ति तर्हि। एवं अतिथिः यः आगन्तुकः जनः अपि न पूज्यते, तदा भारतदेशे अन्ये केपि न प्रविष्टाः एव भवेयुः। वयम् अतिथीनिति मत्वा वयं सर्वान् पूजितवन्तः, तथैव पारतन्त्र्यमपि तथैव तैरेव आगतम्। केचन अतिथयः उत्तमाः अतिथयः, सम्प्रदाय अभिज्ञाः अतिथयः रक्षणं कृतवन्तः, सम्प्रदायं ध्वस्तुम् आगतवन्तः अस्माकम् अतिथयः अस्मान् विनाशयन्ति, विनाशितवन्तश्च। अतः भारतदेशे सर्वेषामपि जीवनम् इदानीमपि रक्षति संस्कृतमेव। सरस्वती श्रुति महसां महीयताम्, श्रुति महती सरस्वती महीयताम् इति वा वयं वदामः। संस्कृताध्ययन अभावात् जीवनं नास्ति इति अमायकाः जनाः सर्वेपि पाश्चात्य विद्यायां जीवनमस्ति इति भ्रमेण प्रविशन्ति। उद्योगिनः उद्योगजीवनम् इत्युक्ते सेवाजीवनमेव मुख्यमिति भ्रमेण भावयित्वा सेवां न प्राप्य, परसेवां न प्राप्य, पितृसेवां त्यक्त्वा, पितृवृत्तिं त्यक्त्वा दरिद्राः जाताः भारतदेशीयाः। तत्र कारणं किमित्युक्ते श्रुतिमहती सरस्वती न श्रिता। अतः श्रुतिमहती सरस्वती, भारतीय भाषा सरस्वती, ब्राह्मी तु भारती भाषा, गीर्वाग्वाणी सरस्वती। अतः तद्वारा अस्माकं जीवनं प्रशान्तं भवति, अस्माकं स्वस्ववृत्तिर्भवति। नो चेत् कः भारतदेशः इति वक्तुं न शक्यते। अस्माकं संस्कृतिः का इति न ज्ञायते, संस्कारः कः इति न ज्ञायते। सर्वेपि समानाः इति मुखप्रीत्या वदामः, अस्माकम् अनुष्ठानं वयं न कुर्मः। परप्रीत्यर्थं यत्र न धारणीयं तत्र अधारणीयवस्त्राणि धारयामः, यत्र धारणीयं तत्र विनीतवेषप्रवेश्यानि तपोवनानि नाम इति वयं न जानीमः। अतः विनीतवेषः नष्टः अभवत्, अस्माकं श्रुतिमहती सरस्वती न श्रिता इति कारणतः। गुरवः ये सन्ति आचार्याः चतुर्षु पीठेषु, तेषां राज्य निर्माणे वा राजकीय निर्माणे वा व्यवस्था निर्माणे वा प्रमाणत्व साधनार्थं आचार्य शंकराः चतुष्पीठ संप्रदायं स्थापितवन्तः। तं संप्रदायम् अपि वयं त्यक्तवन्तः स्वातन्त्र्य आगमनात् अनन्तरमपि। तेन किं भवति इत्युक्ते पाश्चात्य पद्धत्या या राजकीय व्यवस्था सर्वव्यवस्था तथैव जाता। अतः सरस्वती श्रुतिमहती महीयताम्। इदानीमपि यत्किञ्चित् वर्तते भारतदेशे गौरवम् इत्युक्ते श्रुतिमहसां महीयसां सरस्वती आद्रियते इति कृत्वा भारतदेशे पुनः इदानीम् एतादृशं धर्मवचनं वक्तुं किञ्चित् बद्धश्रद्धाः जाताः। वर्ण आश्रम जाति धर्मः कैरपि न त्यक्तव्याः। तद्वारा एव भारतदेशस्य गौरवमासीत्। त्वं स्ववृत्तिं प्रथमं स्वीकुरु, स्वपितरं प्रथमं सेवस्व, मातरं सेवस्व, मात्राज्ञया प्रवर्तस्व वत्से, पित्राज्ञया जीवनं कुरु वत्स, आचार्याज्ञया कार्याणि कुरु इति एषा परम्परा वर्तते। सा परम्परा नाशिता बलात् अस्माभिः। अतः पुनरपि सरस्वती श्रुतिमहती महीयताम्। यः कश्चिदपि अर्हो वा भवतु अनर्हो वा भवतु सर्वेषां वदामः
वदामः इत्युक्ते वदामः, चिन्ता नास्ति, किन्तु योग्यतां विना, पूर्वज्ञानं विना उत्तरज्ञानं कथं भवति? पूर्वश्रद्धां विना उत्तरश्रद्धा कथं भवति? वेदस्यैव वचनमेव वयं न प्रमाणीकुर्मः, वेदस्य अध्ययनं कर्तुं वयं कथम् अर्हाः भवामः? अतः अहम् एतस्मिन् वंशे जातः, वेदरक्षणमेव मम धर्मः इति जनाः तदर्थं जीवनं कुर्युः। तद्वारा सर्वेषामपि जीवनं भवति। वेदार्थं मम जीवनं त्यक्तं यदा, तदा सर्वेपि अरे ज्येष्ठः महाज्ञानी श्रुतिमहान् पुरुषः अपि स्वपुत्रम् अन्यदेव अध्यापयति, स्ववेदं न अध्यापयति, अहं मम व्यवसाय जीवनं कथं पुत्रस्य कृते बोधयामि इति मत्वा सर्वेपि जीवनार्थमेव प्रवृत्ताः। अतः पुनरपि परिवर्तनम् आवश्यकम् अस्माकं सर्वेषामपि। तदर्थं मानसिकीं श्रद्धां वयं प्रथमं ये अग्रजन्मानः इति चिन्तयामः ते वयं प्रयत्नं कुर्मः। अत एव मनुः वदति, एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं पृथिव्यां सर्वं शिक्षेरन् पृथिव्यां सर्वमानवाः इदानीमपि वेदवेत्तुः कृते प्रतीक्षां करोति। केवलं वेदवेत्ता न भवेत्, सः अध्ययनं कुर्यात्, अर्थाध्ययनमपि कुर्यात्। मीमांसाशास्त्रमपि वदति, सामान्यतः भवान् अर्थं जानाति, किन्तु विशेषस्य अर्थस्य यागस्य अध्ययनार्थं भवान् मीमांसाशास्त्रम् अधीयताम्। अध्ययनं करोतु, भवान् मीमांसाशास्त्रस्य अध्ययनं करोतु। सामान्यतः वेदार्थं जानाति भवान्, निरन्तरं शृणोति, अर्थसहितं गुरुणा उपदिष्टः इति कृत्वा। किन्तु याग एव धर्मः। यागः इत्युक्ते परोपकारोपि याग एव। मम जीवनं परोपकारार्थमिति चिन्तयतु, धर्मः सिद्ध्यति। अतः इदानीमपि ये तत्तज्जीवनवृत्तिपराः सन्ति, स्वपुत्रान् स्वस्व जीवनार्थं स्वस्व व्यवहारं बोधयन्तु, स्वस्व जीवनवृत्तिं बोधयन्तु। अनावश्यकतया धनव्ययं कृत्वा विद्या व्यापारार्थं व्यसनपराः न भवन्तु, विद्या व्यापार व्यसनिनः न भवन्तु, धर्म साधना पराः भवेयुः जनाः। तदर्थम् अध्ययनं जीवनाय न इत्यपि श्रुतिमहती सरस्वती वदति। यदि जीवनाय अध्ययनमिति मन्यामहे तर्हि एतेन अध्ययनं न भवति मम, एतेन अध्ययनं न भवति, एतेन अध्ययनं न भवति, तर्हि केन अध्ययनं भवति? वृथा कालक्षेपेण अध्ययनं भवति। अलसत्व निवारणार्थं वेद अस्माकं जीवनं पित्रादिना बोद्धव्यम्। अत एव मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथदेवो भव इति चत्वारः धर्माः अस्माभिः सम्यक् वेदोक्ताः धर्माः सम्यक् परिपाल्यन्ते। सरस्वती श्रुतिमहती महीयताम् इति अस्माभिरपि वक्तुं शक्यते, वयमपि तथा कर्तुं शक्नुमः। अतः वयं जागरणं प्राप्नुमः। जागृहि त्वं भारतीय प्रभातं समुपस्थितं संस्कृतज्ञ प्रयामश्चल। वयं राष्ट्रे जागृयाम, वयं राष्ट्रे जागृयाम। गौरी श्री भारती गीर्वाक वेदमाता सरस्वती, सा सहस्राक्षरा भाषा जगताम् उपजीवनी। गौरी श्रीर्भारती गीर्वाक वेदमाता सरस्वती। समुद्रावयन्ती सलिलानि
अभिद्योतयन्तीव फेनान् समुद्रावयन्ति सलिलानि अभिद्योतयन्तीव फेनान् तरंगापयन्ति शब्दान् प्रोतयन्ति चार्थान् गौरी श्रीर्भारती गीर्वाक् वेदमाता सरस्वती सा प्रणवात्मा चैकपदी सावित्री व्याहृतिर्द्विपदी सर्ग्यजुस्सामाथर्वणैः सा विभान्ति चतुष्पदी शिक्षा व्याकरणं छन्दः कल्पनिरुक्तज्योतिषैः शिक्षा व्याकरण छन्दः कल्पनिरुक्तज्योतिषैः पुराणैः धर्मसद्ग्रन्थैः साष्टापदी भगवती मीमांसा न्याय सांख्यैर्या योग पाशुपतागमैः आयुर्वेद धनुर्वेद गान्धर्वैः सा नवपदी गौरी श्रीर्भारती गीर्वाग्वेदमाता सरस्वती यथोक्ताचरणकृत्यैः विविधं फलं क्षरन्ति परदेवता सा वाङ्मयी प्रतिष्ठिता परमे व्योमनि विद्यारण्यकृपासारा विनयाभूषणोज्ज्वला जगत्कल्याणसङ्कल्पा ब्राह्मी सा शिवकारिणी गौरी श्रीर्भारती गीर्वाक् वेदमाता सरस्वती अतः तया सरस्वत्या वयं प्रेरिताः अद्य श्रुतिमहत्या सरस्वत्या प्रेरिताः प्रकृतिहिताय जीवामः धनसम्पादनाय न जीवामः धर्माय जीवामः धर्मः इत्युक्ते एव अस्माकं वेदोक्तः धर्मः स्वस्व आचारः स्वस्व गृहाचारः स्वस्व ग्रामाचारः स्वस्व सर्वोऽपि आचारः स्वगृहे पालनीयः स्वग्रामे ग्रामाचारः पालनीयः स्वदेशे देशाचारः पालनीयः स्ववृत्तिः न त्यक्तव्या सर्ववृत्तयः आलस्यं निवारयन्ति अलसत्वं निवारयन्ति अतः अलसत्व निवारण वृत्तिपराः भूत्वा कालक्षेपपरायण आधुनिक जीवन अध्ययन जीवनार्थाध्ययन रूप भ्रमं वयं त्यजामः शरीर श्रमं कुर्मः वाक् श्रमं कुर्मः धर्म श्रद्धां कुर्मः श्रुतिप्रियाः स्वजीवनप्रियाः भूत्वा यदि वयं तिष्ठामः सरस्वती श्रुतिमहती महीयतां प्रवर्ततां प्रकृतिहिताय पार्थिवः सरस्वती श्रुतिमहती महीयतां ममापि च क्षपयतु नीललोहितः पुनर्भवम् यदि संस्कृतार्थं नास्ति मम पुनर्भवं क्षपयतु यदि संस्कृतार्थम् अस्ति पुनर्भवमपि मम पुनः वेदार्थं शास्त्रार्थं भवतु इदानीमपि यद् आयुः अस्ति तद् आयुः समग्रमपि एतदर्थमेव भवतु पुनः श्रुत्यर्थं स्मृत्यर्थम् अस्माकम् एतादृश साङ्ग उपाङ्ग वेद अध्ययनार्थं वेद व्याप्त्यर्थं वेदार्थ व्याप्त्यर्थं भवतु इति सर्वोऽपि छात्रः संकल्पं कुर्यात् वेदछात्रः अहमेकः संकल्पं करोमि तर्हि न भवति वयं सर्वेपि वेदपाठशाला आचार्याः सर्वेपि एतादृश श्रद्धया वेदस्य अध्यापनं कुर्युः कथं जीवनं भवति इति वयं पश्यामः चिन्तां न कुर्वन्तु वयं जीवनस्य आचरणं कुर्मः जीवनं कथमिति चिन्तनं कुर्मः कदापि न भवति
मम सम्यक् वृत्तिः अस्ति तर्हि इदानीं सर्व आश्रमाः अपि नष्टाः। सम्यक् अध्ययनं न जातं, वृत्तिः नागता इति चिन्तयति। वृत्तिः आगता किन्तु समीचीना वृत्तिर्नागता इति चिन्तयति। समीचीना वृत्तिः नास्ति, पोषयतु अहमपि पोषयामि, इदानीमेव जन्म प्राप्तवान् पुत्रः किञ्चित् वंशसाराणि ददाति तर्हि मम जीवनं भवति इति भ्रमे वयं स्मः। एवं 50 वर्षाणि वृथा कालक्षेपं कुर्मः। तादृश वृथा कालक्षेपं विनाशयितुं वयं सर्वेपि संस्कृतम् अधियामहे। वास्तवार्थं, वास्तववेदार्थं, वास्तवपुराणार्थं, वास्तव इतिहासार्थं व्याप्य सम्यक् व्यापनं कृत्वा वयं सर्वेपि एकैकस्य देशस्य, एकैकस्य राज्यस्य, एकैकस्य ग्रामस्य, एकैकस्य द्वीपस्यापि अधिपतयः वयं भवामः। नास्ति सन्देहः, वयं विश्वस्य रक्षणं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्याः वयं सर्वेपि भवताम् अमृतरूपैः वचोभिः वयं सर्वे अत्यन्तम् उपकृताः इत्यत्र न सन्देहः। सरलसंस्कृतधारया वयं सर्वेपि पुनीताः। अद्य महान् सन्तोषः। ఇంతవరకు ఆచార్యుల వారు వేదాలను, వేద ధర్మాన్ని రక్షించుటకై ప్రాచీన కాలం నుంచి అనేక మంది పండితులు ప్రయత్నం చేస్తున్నారు. అనేక మంది శాస్త్రజ్ఞులు, విద్వాంసులు అనేక గ్రంథాలను రచించారు. వేదముల యొక్క అర్థాన్ని చక్కగా అవగమనం చేసుకోవాలంటే వేదాంగాలను అధ్యయనం చేయాలి, ఉపవేదాలను అధ్యయనం చేయాలి. వీటన్నిటినీ అధ్యయనం చేయాలి అంటే మనకి సంస్కృత భాష రావాలి. కాబట్టి మీరంతా కూడా, మనమంతా కూడా సంస్కృతం అధ్యయనం చేయాలి అని వారు మనకి ఉద్బోధించారు. ఇంకా అంతేకాదు, అసలు ప్రాంతీయ భాష, ప్రాంతతత్వం అనేది భారతదేశ సంప్రదాయంలో లేదు. తెలుగు ప్రాంతంలో, తెలుగు స్థలంలో ఉండేటువంటి రాజులు తమిళ దేశానికి వెళ్ళారు, తమిళ దేశంలో ఉండే రాజులు ఉత్తర దేశానికి వెళ్ళారు, కర్ణాటక దేశానికి వెళ్ళారు. అలా అందరూ రాజులు, కవులు, పండితులు అందరూ కూడా భారతదేశ సంప్రదాయాన్ని రక్షించడం కోసమే ప్రయత్నం చేశారు. కానీ ఇప్పుడు ఇటువంటి ప్రాంతీయ తత్వాలన్నీ కూడా బాగా ఎక్కువైపోయాయి అని చెప్పారు వారు. తర్వాత సరస్వతి శృతి మహతి మహీయతాం అనేటువంటి దానికి చాలా విస్తృతమైనటువంటి వ్యాఖ్యానాన్ని అందించారు గురువు గారు. నిజంగా మనం అంతా కూడా చాలా ధన్యులం. సరస్వతి శృతి మహతి మహీయతాం, లేకపోతే మహీయసాం అయినా పాఠభేదం ఎట్లా అయినా కానీ ఊరికే ఆ శ్లోకానికి తాత్పర్యం చెప్పుకోవడమో, ప్రతిపదార్థం చెప్పుకోవడమో, రాసుకోవడమో, పరీక్ష కోసం రాసుకోవడమే మనం చేస్తున్నామే తప్పితే దాని గురించి సరస్వతి శృతి మహతి మహీయతాం అనేటువంటి దాని యొక్క వ్యాఖ్యానాన్ని చాలా బ్రహ్మాండంగా చెప్పారు వారు. అంటే శృతేన శాస్త్రశ్రవణేన వేదశ్రవణేన మహతాం గరిష్టానాం మహీయసాం ఉత్కృష్టానాం ఉత్కృష్టశాలి శక్తీనాం కవీనాం పండితానాం వచాంసి శ్రుత్వా. అంటే అటువంటి మహానుభావుల యొక్క ఉత్కృష్టమైనటువంటి పాండిత్యం కలిగినటువంటి మహానుభావుల యొక్క మాటలు విని వేదం యొక్క వేదాన్ని విని, శాస్త్రాన్ని విని మనం దీన్ని రక్షించాలి. అంటే అక్కడ కూడా ఇంకొక గొప్ప విశేషం చెప్పారన్నమాట. శృతి మహతి మహీయతాం, శృతి మహతి సరస్వతి, ఈ మహానుభావుల యొక్క అత్యంత శ్రేష్టమైనటువంటి వాక్కు ఏదైతే ఉందో అది కేవలం ప్రకృతి హితాయ ప్రవర్తతం. ఎంత గొప్ప వ్యాఖ్యానం అండి మహానుభావులు మీరు. ధన్యాహ వయం.
సో ఈ మహానుభావుల యొక్క శృతి మహతి సరస్వతి కూడా ప్రకృతి హితాయ ఏవ ప్రవర్తతాం, సర్వజన రక్షణ కోసమే, లోకహితం కోసమే ప్రవర్తించుగాక అని చాలా గొప్పగా చెప్పారు. ఇదంతా తెలుసుకోవాలంటే తప్పకుండా సంస్కృతం నేర్చుకోవాలి. వారు ఇంతవరకు చక్కగా సరళమైనటువంటి సంస్కృత భాషలోనే చెప్పారు. చాలా చాలా ధన్యవాదాలు. ఇంకా అనేక విషయాలని చెప్పారు. అన్ని ఇక్కడ నేను రాసుకున్నాను, కానీ ఆ సారాంశం అంతా చెప్పాలంటే ఇంకొక గంట పడుతుంది. గురువు గారు చెప్పినటువంటి విషయాలన్నీ కూడా చెప్పాలంటే. కనుక నేను కూడా గురువు గారి పక్షాన, సంస్కృత అకాడమీ పక్షాన మీ అందరినీ ప్రార్థిస్తున్నాను. ఏంటంటే సరళమైనటువంటి సంస్కృత భాష నేర్చుకుందాం. ఎందుకంటే లోకంలో ఏ భాష వేద సంస్కృతం రాకుండా, తర్వాత శాస్త్రజ్ఞానం లేకుండా, ఏదో మిడిమిడి జ్ఞానంతో వేదంలో ఉండేటువంటి విషయాలని వాళ్ళకి ఇష్టం వచ్చినట్టుగా వ్యాఖ్యానం చేస్తూ సామాన్య జనులను తప్పుదారి పట్టిస్తున్నారు. అలా తప్పుదారి పట్టించకుండా ఉండాలి అంటే మనమంతా కూడా వేదాధ్యయనం చేయడానికి, వేదాంగాలు నేర్చుకోవడానికి, ఉపవేదాలు నేర్చుకోవడానికి, సంస్కృతం నేర్చుకోవడానికి ప్రయత్నం చేయాలి. ఈ ధర్మాన్ని, వేదోక్త ధర్మాన్ని రక్షించడానికి ప్రయత్నం చేయాలి అని వారు మనకి ఇంతసేపు ఉద్బోధించారు. ఇక్కడ అనేక మంది పండితులు ఉన్నారు. ముద్దు రాజయ్య గారు, విజయశంకర్ గారు, రవీందర్ గారు, ప్రొఫెసర్ మధులేటి గారు, కొరడే విశ్వనాథ్ శర్మ, రామ్మూర్తి గారు, అనేక మంది, ఇంకా నాకు తెలియని వాళ్ళు చాలా మంది ఉన్నారు. మీలో ఎవరైనా ఏదైనా సందేహం ఉంటే, ఏదైనా గురువు గారిని అడగదలుచుకుంటే, ఎందుకంటే ఇటువంటి మహానుభావులు మనకి చాలా దొరకడం చాలా కష్టము. అలానే లేదు, గురువు గారు ఎప్పుడంటే అప్పుడు దొరుకుతారు, మీరు ఫోన్ లో కూడా మాట్లాడవచ్చు. కాకపోతే ఇటువంటి గొప్ప అవకాశం వచ్చింది కాబట్టి మీలో ఎవరైనా ఏమైనా తెలుసుకోవాలనుకుంటే తప్పకుండా అడగవచ్చు. అహం భవద్భ్యః సర్వేభ్యః స్వాగతం వ్యాహరామి. యః కశ్చన సందేహः వర్తతే, యా కాపి వా యః కోపి వా ప్రశ్నుం శక్నువంతి, సందేహ నివృత్తిం కర్తుం శక్నువంతి. ఆగచ్చంతు. అడుగుతారా ఎవరైనా? నమస్కారం మహోదయ, నా పేరు గాయత్రి. నేను అడగచ్చా చిన్న నా సందేహం? నమస్తే మహోదయ. ఇప్పుడు మనము చాలా విషయాలు పెద్దవాళ్ళు ఆయన చాలా ఉపన్యాసాలు నేను విన్నాను, కానీ ఒక్కటి మాత్రం నాకు ఎప్పుడు సందేహం వస్తుంది. మనమేమో సరస్వతి మాత అని పూజ చేస్తున్నాము, మళ్ళీ చాలా వరకు శిక్ష ఇలాంటివి స్త్రీ లింగంలోనే వాడుతున్నాము, కానీ ఎందుకు స్త్రీకి వేదాలు అయితే ఇప్పుడు బోధించడం లేదు? ఒకప్పుడు బోధించే వాళ్ళు ఋగ్వేదంలోనే మనం చాలా మందిని చూసాము. ఘోష, అపాల, లైక్ చాలా మంది ఉన్నారు. లక్ష, ఊర్వశి. సంక్షిప్తంగా ఉండాలమ్మా ప్లీజ్. అందరు చాలా మంది ఉన్నారు. అది ఎందుకు ఇప్పుడు తల్లికి చెప్తే పిల్లలకు మొత్తం కుటుంబానికి అంతా చెప్పినట్టే అనేది మనకు తెలిసిన విషయమే కదా. ఇది ఎప్పుడు మీరు ఎందుకు దాన్ని ప్రచారం చేయకూడదు అని నా సందేహం, అంతే. నమస్కారం. అహం హరి ఓం. హరి ఓం. జీవనం ద్వివిధం భవతి. ఏ జానంతి తే కర్తుం న శక్నువంతి, ఏ కుర్వంతి తే జ్ఞాతుం న శక్నువంతి సహజతయా. అతః కర్మణి మాతుః కర్మణా జీవనం ప్రధానం. మాతుః కర్మణా జీవనం ప్రధానం భవతి. మాతుః స్వేచ్ఛా న భవతి. స్త్రీణాం శరీరం స్త్రీ అధీనం న భవతి इति अस्माकं भारतीयाः ज्ञातवन्तः. एतदपि श्रुतिरहस्यमेव इति कृत्वा पूर्णमहमपि ज्ञातुं न शक्नोमि. तथापि अहं यावत् जानामि तावद् वदामि. किमर्थं स्त्रियः अध्ययनं नास्ति? अध्ययनं नास्ति इति नास्ति, पाणिग्रहणात् सहाधिकारः इति वर्तते. भर्ता अधीतः अधीतवान् भवति तर्हि भार्या अपि अधीतवती भवति. भर्तुः सकाशे भर्तुः जीवनमेव तस्याः जीवनम्. भर्ता यया वृत्त्या जीवति तया वृत्त्या सा जीवनं कर्तुं शक्नोति, तथैव जीवनं कुर्यात्. सा गृहे पितुः गृहे यावत् जीवनं स्थातुं न शक्नोति. अतः भर्तुः गृहं यदा गच्छति
भर्ता यद्वदति तत्सर्वं तस्याः अधिकारः भवति। पाणिग्रहणात् सः अधिकारः दम्पत्योः। अतः भर्ता यज्जानाति, मंत्रं जानाति तर्हि मंत्रं वदेत्, क्रियां जानाति तर्हि क्रियां वदेत्, अनुष्ठानं जानाति तर्हि अनुष्ठानं वदेत्। अतः भर्तृपराधीना भवेदिति स्त्रियः प्रत्येकम् अध्ययनं नास्ति। यदि प्रत्येकम् अध्ययनं भवति आधुनिककाले, यथा पुत्रः भ्रमेण वा प्रमया वा न ज्ञायते, मम अध्ययनं न समाप्तं, सम्यक् अध्ययनं न जातम् इति कृत्वा पुत्रः विलम्बं करोति। एवं पुत्री अपि विलम्बं करोति तर्हि पितृगृहे एव तस्याः निवासः स्थिरः भवति, अन्यत्र गृहे निवासं कर्तुं न शक्नोति। पूर्वकाले स्त्रीणाम् 8 वर्षा भवेत् कन्या इति नियमः आसीत्। तमिदानीं परिवर्तितवन्तः वयं स्वेच्छया 18 वर्षाणि अथवा 21 वर्षाणि इतोपि एवमेव कुर्मः तर्हि जीवनं कुर्वन्तु, भर्तृजीवनं वा अन्यजीवनं वा कुर्वन्तु, चिन्ता नास्ति इति वयमेव निर्णयं कुर्मः पाश्चात्यवत्। वयं भारतीयाः किमर्थं जाताः इत्युक्ते कुटुम्बजीवनप्रधानः। मातुः स्वातन्त्र्यं न भवति। पिता यस्मिन् कार्ये नियुक्ते तस्मिन् कार्ये संपूर्ण स्वातन्त्र्यं भवति मातुः। पुत्र्याः स्वातन्त्र्यं न भवति। कुतः इत्युक्ते यस्य कृते ददाति स एव पुत्र्याः पतिर्भवति। कथम् अध्ययनार्थम् अवकाशः? नो चेत् विवाहः न कर्तव्यः इति नूतनपद्धतिर्भवति। स्त्रीणां जन्मैव सत्सन्तानार्थं, कुटुम्बार्थं। ब्रह्मचारी भवेत् सर्वो इति नास्ति। ब्रह्मचर्यानन्तरं विवाहः, अतः गृहस्थाश्रमः, तदनन्तरं वानप्रस्थाश्रमः, तदनन्तरं सन्यासाश्रमः। यदा बाल्ये भवति तस्याः ब्रह्मचर्याश्रमस्य बोधनं कः करोति, का करोति इत्युक्ते माता करोति, पिता करोति। ब्रह्मचर्यम् इत्युक्ते अध्ययनमेव ब्रह्मचर्यं न। मातुः द्वारा उपदेशस्वीकरणमपि अध्ययनमेव। पितुः द्वारा वचनस्वीकरणं, जीवनं कथं कर्तव्यमिति। आधुनिककाले अध्ययनं नाम किं वदन्ति? जीविकाध्ययनमेव अध्ययनमिति वदन्ति। तत् मातुः जीवनं, स्त्रियाः जीवनं जीविकाध्ययनमेव स्त्रियाः अध्ययनम्। एकं कुटुम्बं रक्षितुं गच्छति सा, एकं कुटुम्बं स्थापयितुं गच्छति सा। तस्याः समयः कदा लभ्यते अध्ययनार्थं? केवलं स्त्रीत्वमात्रेण तस्याः गौरवं न भवति। स्त्रीत्वेन, मातृत्वेन, एवं कुटुम्बरक्षणेन, एवं आगतानाम् अतिथि अभ्यागतानां कृते उपचारादिकरणेनैव तस्याः जीवनं पूर्णं भवति। एतद् धैर्येण न वदामः तर्हि पुत्रः अपि ब्रह्मचारी 20 वर्षपर्यन्तं, 30 वर्षपर्यन्तमपि पुत्र्याः विवाहः नास्ति, पुत्र्याः अस्यापि विवाहः नास्ति। एवं जीवनपद्धतिरेव नष्टा, नियन्त्रणं नष्टं। मातापितरौ एव न नियन्त्रणं कुर्वन्ति। किञ्चित् अध्ययनम् अधिकं जातं चेत् विवाहः मास्तु इति वदन्ति। किन्तु विवाहः मास्तु इति वदन्ति, किन्तु स्त्रियो वा पुरुषाः वा सङ्गमः मास्तु इति अध्ययनं न कृतवन्तः। परस्त्री दर्शनं पापं, परपुरुष दर्शनं पापं। परस्त्रियं कामेन न पश्येत्, परपुरुषं कामेन न पश्येदिति व्यवस्थापि नष्टा इदानीं। पश्यन्तु, भवन्तः भवत्याः अपि अत्र उपस्थिताः सर्वाः अपि बद्धश्रद्धाः, बाल्ये एव अर्हकाले एव विवाहं कृतवत्यः इति कृत्वा अन्यासां विवाहरहितानां जीवनं सुखमस्ति इति भ्रमं न कुर्वन्तु। गुणवत्यः भवत्यः सम्यक् आलोचयन्तु। वयं कुटुम्बं वर्धयामश्चेदेव अस्माकं ख्यातिर्भवति।
वयं शास्त्रार्थं चर्चां भर्त्रा सह कुर्मः। पूर्वं नास्ति इति